అందరికీ నమస్కారం అండి స్తోత్ర మాలిక ఛానల్కి స్వాగతం అండి ఇవాళ నేను శ్రీ దుర్గా అష్టకం చదువుతున్నాను ఉద్దీపయతున శక్తి మాది శక్తి ధరస్మితం తత్వం యశ్వ మహాత్ సూక్ష్మ मानवोद्भवेति संशयः ज्ञातु ज्ञानं स्वरूपं न्यग्नगुणो ज्ञानगुणो नापि चक्रिया तदिष्यस्य स्वरूपेण वैशिष्ट्यमनवस्थितिः दुर्गे वर्गसंपर्ग संसर्गे सर्वभूतात्मवर्तने दुर्गे वर्गसंसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मले नित्ये नित्यानन्दपदे शिवे शिवे भवानि रुद्राणि जीवात्मपरिशोधिनि अम्बाम्बिकमाताङ्गी पहिमां पाहिमां शिवे सृष्यते विषयाकारा ग्रहणे स्मरणे च दीहि प्रज्ञाविषयतादात्म्या एवं साक्षात् प्रदृश्यते परिणामो यदा स्वप्नः सूक्ष्मस्य स्थूलस्य स्थूलरूपतः जाग्रत्प्रपश्च एषस्य ततीश्वरमहाचितः विकृतिस्सर्वभूतानि प्रकृदेवता सतः पादा स्वयोरात्या विपादिनीयतिपरा भूतानामात्मनः सर्गे संवृतौ च तदात्मिनी प्रभवेत्येवता श्रेष्ठा यत्कल्पना यता मतिः फलस्तुतिः यश्चाष्टकमिदं पुण्यं प्रातरुद्राय मानवः पदेदन्यया भक्त्या सर्वान् ता मानवाप्नुयात् उद्दीपयतु न शक्ति मारिशक्तेर्धरस्मितं तत्त्वं यस्य महातुमूक्ष्म मानवोद्धवेति संशयः ज्ञातु ज्ञानं स्वरूपं न्यग्नगुणो नापि चक्रिया ज्ञानगुणो नापि चक्रिया यदिष्यस्य स्वरूपेण वैशिष्ट्यमनवस्थितिः दुर्गे वर्गसंसर्गे सर्वभूतात्मवर्तने दुर्गे वर्गसंसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मदे नित्ये नित्यानन्दपदे शिवे शिवे भवानि रुद्राणि अम्बा अम्बिकमाताङ्गी पहिमां पहिमां शिवे दृश्यते विषयाकारा ग्रहणे स्मरणे च दीहि प्रज्ञा विषयतादात्म्या एवं साक्षात् प्रदृश्यते परिणामो यदा स्वप्ना सूक्ष्मस्य स्थूलस्य स्थूलरूपतः जाग्रत्प्रपश्च येशस्यारमहाचितः विकृतिस्सर्वभूतानि प्रकृदुर्घदेवता सतः पादास्तयोरात्या त्रिपादिनीयते परा भूतानामात्मनः सर्गे संवृतौ च तदात्मिनी श्रेष्ठा यत्कल्पनायदा मतिः फलस्तुतिः यश्चाष्टकमिरं पुण्यं प्रातरुदाय मानवः पतेदन्यया भक्त्या सर्वान् कामानवाप्नुयात् उद्दीपयतु न शक्ति मारिशक्तेर्धरस्मितं तत्त्वं यस्य महात्म क्ष्म मानवोद्धवेति संशयः ज्ञातु ना ज्ञानं स्वरूपं न्यग्नगुणो नापि चक्रिया ज्ञानगुणो नापि चक्रिया यदिष्यस्य स्वरूपेण वैशिष्ट्यमनवस्थितिः दुर्गे वर्गसं दुर्गे वर्गसंसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मले नित्ये नित्यानन्दपदे शिवे भवानी पाहिमां, पाहिमां शिवे भवानी रुद्राणि जीवात्मपरिशोधिनि अम्बाम्बिकमाताङ्गी पहि मां पहि मां शिवे दृश्यते विषयाकार ग्रहणे स्मरणे च दीहि प्रज्ञाविषयतादात्म्या मेवं साक्षात् प्रदृश्यते परिणामो यदा स्वप्नः सूक्ष्मस्य स्थूलस्य स्थूलरूपतः जाग्रत्प्रपश्च एषस्य तदेश्वरमहाचितः विकृतिस्सर्वभूतानि प्रकृदुर्घदेवता सतः पादास्तयोरात्या त्रिपादिनीयते परा भूतानामात्मनः सर्गे संवृतौ च तदात्मिनी प्रभवेद्देवता श्रेष्ठा यत्कल्पनाना यदा मतिः फलस्तुतिः यश्चास्तकमिदं पुण्यं प्रातरुद्धाय मानवः पतेदन्यया भक्त्या सर्वान् कामानवाप्नुयात्